ओम श्रौत्रार्हन्ति चणैर्पुण्यैर्महर्षिभिरहृदिवन् तोष्टुयमानोऽप्यगुणो विभुर्व्ययतेतरां पूर्वार्धे कथितास्तुर्यपञ्चमाध्यायवर्तिनः प्रत्यया अथ कथ्यन्ते तृतीयाध्यायगोचराः। नमः सर्वेभ्यः श्रोतृभ्यः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तिङन्ते चुरादिप्रकरणं पठन्तः स्मः। प्रकरणस्यास्य अस्माकं क्रमे तत्र 37 पाठः गतपाठः प्रवृत्तः। अस्मिन् 37 पाठे तत्र आदौ वयं दृभीभये इति ईदितं धातुं पठितवन्तः। ततः दृभसन्दर्भे, ततः श्रथमोक्षणे, अयं श्रथ इति हिंसायामपि भवतीति केचन कथयन्ति। ततः मी गतौ, ततः ग्रन्थबन्धने, ततः शीक आमर्षणे, ततः चीक इत्यपि आमर्षणार्थकः, ततः च अर्धहिंसायाम् इति अयं च धातुः पठितः। गतपाठे व्याख्यापङ्क्तिः नयाका विपठिता अभूत्। एतावानेव विशेषः चुरादिप्रकरणस्य गते 37 पाठे प्रवृत्तः। अधुना तावत् चुरादिप्रकरणस्य 38 पाठः अस्मत्क्रमे आरब्धो भवति। अत्र अग्रिमः धातुः हिसि, हिंसायाम् इति पठ्यते। अयम् इदित् वर्तते। इदित्वान् नुमागमः भवति। आदृशीयत्वात् णिच् विकल्प्यते। यद्यपि इदत्करणसामर्थ्यादपि णिच् विकल्पः भवति, परन्तु नुमर्थम् इदित्करणम् अत्र सप्रयोजनकं भवति। मूले उच्यते हिनस्ति इति श्नमि गतम्, अर्थात् हिंसार्थकः तत्र रुदादिगणे धातुः पठितः एषः। अस्तु, णिचि नुमि हिंसि इति धातुः भवति। अस्य लटिपरस्मैपदपक्षे हिंसयति, हिंसयतः, हिंसयन्ति, हिंसयसि, हिंसयथः, हिंसयथ, हिंसयामि, हिंसयावः, हिंसयामः आत्मनेपदपक्षे हिंसयते, हिंसयेते, हिंसयेते, हिंसयन्ते, हिंसयेथे, हिंसयध्वे, हिंसये, हिंसयावहे, हिंसयामः। अपि च हिसि इति धातुना सह 38 पाठस्यापि आरम्भः जातः भवति इत्यपि अस्माकं स्मरणे भवतु। अस्तु, नाम संख्याक्रमः सामान्यतया तावदेव। आत्मनेपदे लिटि हिंसयाञ्चकार, हिंसयाञ्चकृतुः, हिंसयाञ्चक्रुः, हिंसयाञ्चकर्थ, हिंसयाञ्चकृतुः, हिंसयाञ्चक्र, हिंसयाञ्चकार, हिंसयाञ्चकर, हिंसयाञ्चकृप, हिंसयाञ्चकृप। भुवि लिटि हिंसयां बभूव, हिंसयां बभूवतुः, हिंसयां बभूव, हिंसयां बभूविथ, हिंसयां बभूवथुः, हिंसयां बभूव, हिंसयां बभूव, हिंसयां बभूविव, हिंसयां बभूविम। असिलिटि हिंसयामास, हिंसयामासतुः, हिंसयामासुः, हिंसयामासिथ, हिंसयामासथुः, हिंसयामास, हिंसयामास, हिंसयामासिव, हिंसयामासिम। आत्मनेपदपक्षे हिंसयाञ्चक्रे, हिंसयाञ्चक्राते, हिंसयाञ्चक्रिरे, हिंसयाञ्चकृषे, हिंसयाञ्चक्राथे, हिंसयाञ्चकृड्वे, हिंसयाञ्चक्रे, हिंसयाञ्चकृपहे, हिंसयाञ्चकृमहे। ततः लुटिपरस्मैपदपक्षे हिंसयिता, हिंसयितारौ, हिंसयितारः, हिंसयितासि, हिंसयितास्थः, हिंसयितास्था, हिंसयितास्मि, हिंसयितास्वः, हिंसयितास्मः आत्मनेपदपक्षे हिंसयिता, हिंसयितारौ, हिंसयितारः, हिंसयितासे, हिंसयितासाथे, हिंसयिताद्वे, हिंसयिताहे,
हिंसयिता स्वहे हिंसयिता स्महे लृटि परस्मैपदपक्षे हिंसयिष्यति हिंसयिष्यतः हिंसयिष्यन्ति हिंसयिष्यसि हिंसयिष्यथः हिंसयिष्यथ हिंसयिष्यामि हिंसयिष्यावः हिंसयिष्यामः आत्मनेपदपक्षे हिंसयिष्यते हिंसयिष्येते हिंसयिष्यन्ते हिंसयिष्यसे हिंसयिष्येथे हिंसयिष्यध्वे हिंसयिष्ये हिंसयिष्यावहे हिंसयिष्यामहे ततः लोटि परस्मैपदपक्षे हिंसयतु हिंसयतात् हिंसयतां हिंसयन्तु हिंसय हिंसयतात् हिंसयतं हिंसयत हिंसयानि हिंसयाव हिंसयामः आत्मनेपदपक्षे हिंसयतां हिंसयेतां हिंसयन्तां हिंसयस्व हिंसयेतां हिंसयध्वं हिंसयै हिंसयावहै हिंसयामहै ततः लङि परस्मैपदपक्षे अहिंसयत् अहिंसयताम् अहिंसयन् अहिंसयः अहिंसयतम् अहिंसयत अहिंसयम् अहिंसयाव अहिंसयाम आत्मनेपदपक्षे अहिंसयत अहिंसयेताम् अहिंसयन्त अहिंसयथाः अहिंसयेथाम् अहिंसयध्वम् अहिंसये अहिंसयावहि अहिंसयामहि ततः विधिलिङि परस्मैपदपक्षे हिंसयेत् हिंसयेतां हिंसयेयुः हिंसयेः हिंसयेतं हिंसयेत हिंसयेयं हिंसयेव हिंसयेम आत्मनेपदपक्षे हिंसयेता हिंसयेयातां हिंसयेरन् हिंसयेथाः हिंसयेयाथां हिंसयेध्वं हिंसयेय हिंसयेवहि हिंसयेमहि आशीर्लिङि परस्मैपदपक्षे हिंस्यात् हिंस्यास्तां हिंस्यासुः हिंस्याः हिंस्यास्तं हिंस्यास्त हिंस्यासं हिंस्यास्व हिंस्यास्म आत्मनेपदपक्षे हिंसयीषीष्ट हिंसयीषीयास्तां हिंसयीषीरन् हिंसयीषीष्ठाः हिंसयीषीयास्तां हिंसयीषीढ्वं हिंसयीषीय हिंसयीषीवहि हिंसयीषीमहि ततः लुङि परस्मैपदपक्षे अजिहिंसत् अजिहिंसताम् अजिहिंसन् अजिहिंसः अजिहिंसतम् अजिहिंसत अजिहिंसम् अजिहिंसाव अजिहिंसाम आत्मनेपदपक्षे अजिहिंसत अजिहिंसेताम् अजिहिंसन्त अजिहिंसथाः अजिहिंसेथाम् अजिहिंसध्वम् अजिहिंसे अजिहिंसावहि अजिहिंसामहि ततः लृङि परस्मैपदपक्षे अहिंसयिष्यत् अहिंसयिष्यताम् अहिंसयिष्यन् अहिंसयिष्यः अहिंसयिष्यतम् अहिंसयिष्यत अहिंसयिष्याव अहिंसयिष्या अहिंसयिष्यम् अहिंसयिष्याव अहिंसयिष्यम् अहिंसयिष्याम इति बहुवचने आत्मनेपदपक्षे अहिंसयिष्यत अहिंसयिष्येताम् अहिंसयिष्यन्त अहिंसयिष्यथाः अहिंसयिष्येथाम् अहिंसयिष्यध्वम् अहिंसयिष्ये अहिंसयिष्यावहि अहिंसयिष्यामहि इति णिच् पक्षे रूपाणि णिजभावपक्षे हिंसति हिंसतः हिंसन्ति हिंससि हिंसथः हिंसथ हिंसामि हिंसावः हिंसामः लिटि जिहिंस जिहिंसतुः जिहिंसुः जिहिंसिथ जिहिंसथुः जिहिंस जिहिंस जिहिंसिव जिहिंसिम ततः लुटि हिंसिता हिंसितारौ हिंसितारः हिंसितासि हिंसितास्थः हिंसितास्थ हिंसितास्मि हिंसितास्वः हिंसितास्मः लृटि हिंसिष्यति हिंसिष्यतः हिंसिष्यन्ति हिंसिष्यसि हिंसिष्यथः हिंसिष्यथ हिंसिष्यामि हिंसिष्यावः हिंसिष्यामः लोटि हिंसतु हिंसतात् हिंसतां हिंसन्तु हिंस हिंसतात् हिंसतं हिंसत हिंसानि हिंसाव हिंसाम लङि अहिंसत् अहिंसताम् अहिंसन् अहिंसः अहिंसतम् अहिंसत अहिंसम् अहिंसाव अहिंसाम विधिलिङि हिंसेत् हिंसेतां हिंसेयुः हिंसेः हिंसेतं हिंसेत हिंसेयं हिंसेव हिंसेम आशीर्लिङि हिंस्यात् हिंस्यास्तां हिंस्यासुः हिंस्याः हिंस्यास्तं हिंस्यास्त हिंस्यासं हिंस्यास्व हिंस्यास्म लुङि अहिंसीत् अहिंसीत् अहिंसिष्टाम् अहिंसिषुः अहिंसीः अहिंसिष्टम् अहिंसिष्ठ अहिंसिषम् अहिंसिष्व अहिंसिष्म लृङि अहिंसिष्यत् अहिंसिष्यताम् अहिंसिष्यन् अहिंसिष्यः अहिंसिष्यतम् अहिंसिष्यत अहिंसिष्यम् अहिंसिष्याव अहिंसिष्याम इति इमानि रूपाणि हिसि हिंसायामिति धातोः भवन्ति अग्रे धातुः अस्ति अर्हपूजायां
पूजार्थकः धातुः एषः। णिचि अर्हि इति धातुः सम्पद्यते। अत्र लटि परस्मैपदपक्षे अर्हयति अर्हयतः अर्हयन्ति अर्हयसि अर्हयथः अर्हयथ अर्हयामि अर्हयावः अर्हयामः। आत्मनेपदपक्षे अर्हयते अर्हयेते अर्हयन्ते अर्हयसे अर्हयेथे अर्हयत्थे अर्हये अर्हयावहे अर्हयामहे। लिटि परस्मैपदपक्षे अर्हयाञ्चकार अर्हयाञ्चक्रतुः अर्हयाञ्चक्रुः अर्हयाञ्चकर्थ अर्हयाञ्चक्रतुः अर्हयाञ्चक्र अर्हयाञ्चकार अर्हयाञ्चकर अर्हयाञ्चकृप अर्हयाञ्चकृम। लिटि भुवि लिटि अर्हयां बभूव अर्हयां बभूवतुः अर्हयां बभूवुः अर्हयां बभूविध अर्हयां बभूवथुः अर्हयां बभूव अर्हयां बभूव अर्हयां बभूविव अर्हयां बभूविम। लिटि असि अर्हयामास अर्हयामासतुः अर्हयामासुः अर्हयामासिथ अर्हयामासथुः अर्हयामास अर्हयामास अर्हयामासिव अर्हयामासिम। ततः आत्मनेपदपक्षे अर्हयाञ्चक्रे अर्हयाञ्चक्राते अर्हयाञ्चक्रिरे अर्हयाञ्चक्रिरे अर्हयाञ्चक्राथे अर्हयाञ्चकृड्भे अर्हयाञ्चक्रे अर्हयाञ्चकृबहे अर्हयाञ्चकृमहे। ततः लुटि परस्मैपदपक्षे अर्हयिता अर्हयितारौ अर्हयितारः अर्हयितासि अर्हयितास्थः अर्हयितास्थ अर्हयितास्मि अर्हयितास्वः अर्हयितास्मः। आत्मनेपदपक्षे अर्हयिता अर्हयितारौ अर्हयितारः अर्हयितासे अर्हयितासाथे अर्हयिताद्वे अर्हयिताहे अर्हयितास्वहे अर्हयितास्महे। लृटि परस्मैपदपक्षे अर्हयिष्यति अर्हयिष्यतः अर्हयिष्यन्ति अर्हयिष्यसि अर्हयिष्यथः अर्हयिष्यथ अर्हयिष्यामि अर्हयिष्यावः अर्हयिष्यामः। आत्मनेपदपक्षे अर्हयिष्यते अर्हयिष्येते अर्हयिष्यन्ते अर्हयिष्यसे अर्हयिष्येथे अर्हयिष्यद्वे अर्हयिष्ये अर्हयिष्यावहे अर्हयिष्यामहे। ततः लोटि परस्मैपदपक्षे अर्हयतु अर्हयतात् अर्हयताम् अर्हयन्तु अर्हय अर्हयतात् अर्हयतम् अर्हयत अर्हयाणि अर्हयाव अर्हयामः। आत्मनेपदपक्षे अर्हयताम् अर्हयेताम् अर्हयन्ताम् अर्हयस्व अर्हयेथाम् अर्हयध्वम् अर्हयै अर्हयावहै अर्हयामहै। ततः लङि परस्मैपदपक्षे तदेव आटश्च आडजादीनाम् आटश्च इति लुङ् लङ् लृङ्षु समर्थव्यं। धातुः अजादिः इत्यतः। परस्मैपदपक्षे आर्हयत् आर्हयताम् आर्हयन् आर्हयः आर्हयतम् आर्हयत आर्हयम् आर्हयाव आर्हयाम। ततः आत्मनेपदपक्षे आर्हयत आर्हयेताम् आर्हयन्त आर्हयथाः आर्हयेथाम् आर्हयध्वम् आर्हये आर्हयावहि आर्हयामहि। विधिलिङ्गि परस्मैपदपक्षे अर्हयेत् अर्हयेताम् अर्हयेयुः अर्हयेः अर्हयेतम् अर्हयेत अर्हयेयम् अर्हयेव अर्हयेम। आत्मनेपदपक्षे अर्हयेत अर्हयेयाताम् अर्हयेरन् अर्हयेथाः अर्हयेयाथाम् अर्हयेध्वम् अर्हयेय अर्हयेवहि अर्हयेमहि। आशीलिङ्गि परस्मैपदपक्षे अर्ह्यात् अर्ह्यास्ताम् अर्ह्यासुः अर्ह्याः अर्ह्यास्तम् अर्ह्यास्त अर्ह्यासम् अर्ह्यास्व अर्ह्यास्म। आत्मनेपदपक्षे अर्हयिषीष्ट अर्हयिषीयास्ताम् अर्हयिषीरन् अर्हयिषीष्ठाः अर्हयिषीयास्थाम् अर्हयिषीढ्वम् अर्हयिषीय अर्हयिषीवहि अर्हयिषीमहि। ततः लुङि परस्मैपदपक्षे आर्जिहत् आर्जिहताम् आर्जिहन् आर्जिहः आर्जिहतम् आर्जिहत आर्जिहम् आर्जिहाव आर्जिहाम। आत्मनेपदपक्षे आर्जिहत आर्जिहेताम् आर्जिहन्त आर्जिहथाः आर्जिहेथाम् आर्जिहध्वम् आर्जिहे आर्जिहावहि आर्जिहामहि। ततः लृङि परस्मैपदपक्षे आर्हयिष्यत् आर्हयिष्यताम् आर्हयिष्यन् आर्हयिष्यः आर्हयिष्यतम् आर्हयिष्यत आर्हयिष्यम् आर्हयिष्याव आर्हयिष्याम। आत्मनेपदपक्षे आर्हयिष्यत आर्हयिष्येताम् आर्हयिष्यन्त आर्हयिष्यथाः आर्हयिष्येथाम् आर्हयिष्यध्वम् आर्हयिष्ये आर्हयिष्यावहि आर्हयिष्यामहि। ततः लटि परस्मैपदपक्षे निजभावपक्षे च
अर्हति अर्हतः अर्हन्ति अर्हसि अर्हतः अर्हथा अर्हामि अर्हावः अर्हामः लिटि तस्मान्नुड्द्विहलः इति स्मर्तव्यम् आनर्ह आनर्हतुः आनर्हः आनर्हुः आनर्हिथ आनर्हतुः आनर्ह आनर्ह आनर्हिब आनर्हिम लुटि अर्हिता अर्हितारौ अर्हितारः अर्हितासि अर्हितास्थः अर्हितास्थ अर्हितास्मि अर्हितास्वः अर्हितास्मः लृटि अर्हिष्यति अर्हिष्यतः अर्हिष्यन्ति अर्हिष्यसि अर्हिष्यत्थः अर्हिष्यथ अर्हिष्यामि अर्हिष्यावः अर्हिष्यामः लोटि अर्हतु अर्हतात् अर्हताम् अर्हन्तु अर्ह अर्हतं तात् अर्हतम् अर्हत अर्हाणि अर्हाव अर्हाम लङि आर्हत् आर्हताम् आर्हन् आर्हः आर्हतम् आर्हत आर्हम् आर्हाव आर्हाम विधिलिङि अर्हेत् अर्हेताम् अर्हेयुः अर्हेः अर्हेतम् अर्हेत अर्हेयम् अर्हेव अर्हेम आशीलिङि अर्ह्यात् अर्ह्यास्ताम् अर्ह्यासुः अर्ह्याः अर्ह्यास्तम् अर्ह्यास्त अर्ह्यासम् अर्ह्यास्व अर्ह्यास्म लुङि आर्हीत् आर्हिष्टाम् आर्हिषुः आर्हीः आर्हिष्टम् आर्हिष्ट आर्हिषम् आर्हिष्व आर्हिष्म लृङि आर्हिष्यत् आर्हिष्यताम् आर्हिष्यन् आर्हिष्यः आर्हिष्यतम् आर्हिष्यत आर्हिष्यम् आर्हिष्याप आर्हिष्याम इति एतद्धातुगतानि रूपाणि इमानि भवन्ति। अग्रे मूले कथयति आङः षद पद्यर्थे इति एवं खलु कोऽर्थः नाम आङ् उपसर्गपूर्वकः यः षद इति धातुः वर्तते सः पद्यर्थे भवति इति पद्यर्थो नाम गतिविशेषः पदगतौ इति उच्यते खलु तत्र आसादयतीति णिचपक्षे रूपमुक्तमस्ति निजभावपक्षे आसीदति इति च रूपमुक्तमस्ति आसीदति इत्यत्र स्मारयति पाग्रहात् महास्थाम्नादाण इत्यादिना सीदादेशः नाम णिजभावपक्षे एषा चर्चा क्रियमाणा अस्ति ग्रन्थकारेण तथा लुटः आसत्ता इति रूपं कथयति अनिट् अयम् इति ज्ञापयितुं नाम णिजभावपक्षे अनिट् ततः आसात्सीत् इति णिजभावपक्षे लुटः लुङः च एकं रूपं लिखति अस्तु वयं तु क्रमशः रूपाणि आङ् उपसर्गपूर्वकस्य अस्य षद् इति धातोः कथयामः तत्र लटि परस्मैपदपक्षे नाम आसद् णिच् इत्यवस्थायाम् उपधः वृद्धिः जायते धात्वादेशः सः इति तु भवत्येव अतः आसाद् इ आसादि इति तत्र धातुः निर्मितः भवति अस्य लटि परस्मैपदपक्षे आसादयति आसादयतः आसादयन्ति आसादयसि आसादयथः आसादयथ आसादयामि आसादयावः आसादयामः आत्मनेपदपक्षे आसादयते आसादयेते आसादयन्ते आसादयसे आसादयेते आसादयध्वे आसादये आसादयावहे आसादयामहे ततः लिटि परस्मैपदपक्षे आसादयाञ्चकार आसादयाञ्चक्रुतुः आसादयाञ्चक्रुः आसादयाञ्चकर्थ आसादयाञ्चक्रुतुः आसादयाञ्चक्र आसादयाञ्चकार आसादयाञ्चक्र आसादयाञ्चकृव आसादयाञ्चक्रम भूलिटि आसादयां बभूव आसादयां बभूवतुः आसादयां बभूवुः आसादयां बभूविथ आसादयां बभूवथुः आसादयां बभूव आसादयां बभूव आसादयां बभूविव आसादयां बभूविमः एवं खलु ततः असिलिटि आसादयामास आसादयामासतुः आसादयामास आसादयामासिथ आसादयामा सथुः आसादयामास आसादयामास आसादयामासिव आसादयामासिम आत्मनेपदपक्षे आसादयाञ्चक्रे आसादयाञ्चक्राते आसादयाञ्चक्रिरे आसादयाञ्चकृषे आसादयाञ्चक्राथे आसादयाञ्चकृड्वे आसादयाञ्चक्रे आसादयाञ्चकृवहे आसादयाञ्चकृमहे
ततः लुटि परस्मैपदपक्षे आसादयिता आसादयितारौ आसादयितारः आसादयितासि आसादयितास्थः आसादयितास्थ आसादयितास्मि आसादयितास्वः आसादयितास्मः। ततः आत्मनेपदपक्षे लुटि आसादयते नैव आसादयिता आसादयितारौ आसादयितारः आसादयितासे आसादयिताद्वे आसादयिताहे आसादयितास्वहे नैव आसादयिताहे आसादयितास्वहे आसादयितास्महे। लृटि परस्मैपदपक्षे आसादयिष्यति आसादयिष्यतः आसादयिष्यन्ति आसादयिष्यसि आसादयिष्यथः आसादयिष्यथ आसादयिष्यामि आसादयिष्यावः आसादयिष्यामः। आत्मनेपदपक्षे आसादयिष्यते आसादयिष्येते आसादयिष्यन्ते आसादयिष्यसे आसादयिष्येथे आसादयिष्यद्वे आसादयिष्ये आसादयिष्यावहे आसादयिष्यामहे। ततः लोटि परस्मैपदपक्षे असादयतु असादयताम् असादयन्तु असादय असादयतम् असादयत असादयानि असादयाव असादयाम। ततः आत्मनेपदपक्षे आसादयताम् आसादयेताम् आसादयन्ताम् आसादयस्व आसादयेथाम् आसादयेध्वम् आसादयेय आसादयेवहि नैव आसादयै आसादयावहै आसादयामहै। लङि परस्मैपदपक्षे आसादयत् आसादयताम् आसादयन् आसादयः आसादयतम् आसादयत आसादयम् आसादयाव आसादयाम। आत्मनेपदपक्षे आसादयत आसादयेताम् आसादयन्त आसादयथाः आसादयेथाम् आसादयेध्वम् आसादये आसादयावहि आसादयामहि। विधिलिङि परस्मैपदपक्षे आसादयेत् आसादयेताम् आसादयेयुः आसादयेयुः आसादयेः आसादयेतम् आसादयेत आसादयेयम् आसादयेयव आसादयेम। आत्मनेपदपक्षे आसादयेत आसादयेयाताम् आसादयेरन् आसादयेथाः आसादयेयाताम् आसादयेध्वम् आसादयेय आसादयेवहि आसादयेमहि। तत्र लुङ्लङ्लृङ्षु आडागमे सत्यपि भेदो नास्ति, यतोहि आङ् उपसर्गः तु आदौ एव अस्ति, वृद्धेः अनन्तरमपि आ इत्येव लभ्यते इति भावः। अस्तु। ततः आशीलिङि परस्मैपदपक्षे आसाद्यात् आसाद्यास्ताम् आसाद्यासुः आसाद्याः आसाद्यास्तम् आसाद्यास्त आसाद्यासम् आसाद्यास्व आसाद्यास्म। आत्मनेपदपक्षे आम् आसादयीषीष्ट आसादयीषीयास्ताम् आसादयीषीरन् आसादयीषीष्ठाः आसादयीषीयास्ताम् आसादयीषीढ्वम् आसादयीषीय आसादयीषीवहि आसादयीषीमहि। ततः लुङि परस्मैपदपक्षे आसीषदत् आसीषदताम् आसीषदन् आसीषदः आसीषदतम् आसीषदत आसीषदम् आसीषदाव आसीषदाम। आत्मनेपदपक्षे आसीषदत आसीषदेताम् आसीषदन्त आसीषदथाः आसीषदेथाम् आसीषदध्वम् आसीषदे आसीषदावहि आसीषदामहि। ततः लृङ् परस्मैपदपक्षे असादयिष्यत् असादयिष्यताम् असादयिष्यन् असादयिष्यः असादयिष्यतम् असादयिष्यत असादयिष्यम् असादयिष्याव असादयिष्याम। आत्मनेपदपक्षे असादयिष्यत असादयिष्येताम् असादयिष्यन्त असादयिष्यथाः असादयिष्येथाम् असादयिष्यध्वम् असादयिष्ये असादयिष्यावहि असादयिष्यामहि इति णिजपक्षे रूपाणि णिजभावपक्षे रूपाणि मूले एकं रूपं दत्तमस्ति। आसीदति पाग्रहात्मा इति सी आदेशः अपि तत्र भवति इति भावः। अस्तु। एवं खलु शपि परतः एव अयम् आदेशः। अतः तत्र लटि परस्मैपदपक्षे आसीदति आसीदतः आसीदन्ति आसीदसि आसीदथः आसीदथ आसीदामि आसीदावः आसीदामः इति। तदनन्तरं लिटि आससाद आससाद आसेदतुः आसेदुः आसेदिथ आसेदथुः आसेद आसेद आसेदिव आसेदिम। ततः लुटः रूपं मूले दत्तमस्ति आसक्ता
आसक्ता आसक्तारो आसक्तारः आसक्तासि आसक्तास्थः आसक्तास्थ आसक्तास्मि आसक्तास्वः आसक्तास्मः। लृटि आसत्स्यति आसत्स्यतः आसत्स्यन्ति आसत्स्यसि आसत्स्यथः आसत्स्यथः आसत्स्यामि आसत्स्यावः आसत्स्यामः। अग्रे लोटि आसीदतु आसीदताम् आसीदतम् आसीदतु आसीदताम् नैव पुनः वदामि आसीदतु आसीदतात् आसीदताम् आसीदन्तु आसीदथाः आसीदतं नैव आसीद आसीदतात् आसीदतम् आसीदत आसीदम् आसीदाव आसीदाम। एवं खलु। ततः लुटः अनन्तरं लङ्लकारः आसीदत् आसीदताम् आसीदन् आसीदः आसीदतम् आसीदत आसीदम् आसीदाव आसीदाम। विधिलिङ्गि आसीदेत् आसीदेताम् आसीदेयुः आसीदेः आसीदेतम् आसीदेत आसीदेयम् आसीदेव आसीदेम। ततः आशीलिङ्गलकारे आसद्यात् आसद्यास्ताम् आसद्यासुः आसद्याः आसद्यास्तम् आसद्यास्त आसद्यासम् आसद्यास्व आसद्यास्म। मुङि असात्सीत् असात्सिष्टाम् असात्सिषुः असात्सीः असात्सिष्टम् असात्सिष्ठ असात्सिषम् असात्सिष्व असात्सिष्म। लृङि असात्स्यत् आसत्स्यत् आसत्स्यताम् आसत्स्यन् आसत्स्यः आसत्स्यतम् आसत्स्यत आसत्स्यम् आसत्स्याव आसत्स्याम इति इमानि रूपाणि षदपद्यर्थे इत्येतस्य धातोः भवन्ति। अग्रे धातुः भवति शुण्ठशौचकर्मणि इति। शौचकर्मार्थे अयं धातुः भवति। अत्र निजभावपक्षे रूपाणि कथयति शुन्धित अशुन्धीत अशुन्धिष्टाम् इति। वयं णिचसहितानि रूपाणि आदौ कथयामः। तत्र णिचि शुन्धि इति धातुः भवति। अस्य लटिपरस्मैपदपक्षे शुन्धयति शुन्धयतः शुन्धयन्ति शुन्धयसि शुन्धयथः शुन्धयथ शुन्धयामि शुन्धयावः शुन्धयामः। आत्मनेपदपक्षे शुन्धयते शुन्धयेते शुन्धयन्ते शुन्धयसे शुन्धयेथे शुन्धयत्थे शुन्धये शुन्धयावहे शुन्धयामहे। लिटि परस्मैपदपक्षे शुन्धयाञ्चकार शुन्धयाञ्चक्रतुः शुन्धयाञ्चक्रुः शुन्धयाञ्चक्रथ शुन्धयाञ्चकर्थ शुन्धयाञ्चक्रतुः शुन्धयाञ्चक्र शुन्धयाञ्चकार शुन्धयाञ्चक्रुः शुन्धयाञ्चक्रुम। ततः भुविलिटि शुन्धयां बभूव शुन्धयां बभूवतुः शुन्धयां बभूवुः शुन्धयां बभूविथ शुन्धयां बभूवतुः शुन्धयां बभूव शुन्धयां बभूव शुन्धयां बभूविव शुन्धयां बभूविम। असिलिटि शुन्धयामास शुन्धयामासतुः शुन्धयामासतुः शुन्धयामास शुन्धयामासतुः शुन्धयामास शुन्धयामासिव शुन्धयामासतुः शुन्धयामास शुन्धयामास शुन्धयामासिव शुन्धयामासिम। ततः आत्मनेपदपक्षे शुन्धयाञ्चक्रे शुन्धयाञ्चक्राते शुन्धयाञ्चक्रिरे शुन्धयाञ्चकृषे शुन्धयाञ्चक्राथे शुन्धयाञ्चकृड्ढे शुन्धयाञ्चक्रे शुन्धयाञ्चकृपहे शुन्धयाञ्चकृमहे। लुटि परस्मैपदपक्षे शुन्धयिता शुन्धयितारौ शुन्धयितारः शुन्धयितासि शुन्धयितास्थः शुन्धयितास्थ शुन्धयितास्मि शुन्धयितास्वः शुन्धयितास्मः। आत्मनेपदपक्षे शुन्धयिता शुन्धयितारौ शुन्धयितारः शुन्धयितासे शुन्धयितासाथे शुन्धयिताद्वे शुन्धयिताहे शुन्धयितास्वहे शुन्धयितास्महे। लृटि परस्मैपदपक्षे शुन्धयिता शुन्धयितारौ नैव शुन्धयिष्यति शुन्धयिष्यतः शुन्धयिष्यन्ति शुन्धयिष्यसि शुन्धयिष्यथः शुन्धयिष्यथ शुन्धयिष्यामि शुन्धयिष्यावः शुन्धयिष्यामः। आत्मनेपदपक्षे शुन्धयिष्यते शुन्धयिष्येते शुन्धयिष्यन्ते शुन्धयिष्यसे शुन्धयिष्येथे शुन्धयिष्यद्धे
शुन्धयिष्ये शुन्धयिष्यावहे शुन्धयिष्यामहे। ततः लोटि परस्मैपदपक्षे शुन्धयतु शुन्धयतात् शुन्धयतां शुन्धयन्तु शुन्धय शुन्धयतात् शुन्धयतं शुन्धयता शुन्धयानि शुन्धयाव शुन्धयाम। आत्मनेपदपक्षे शुन्धयतां शुन्धयेतां शुन्धयन्तां शुन्धयस्व शुन्धयेतां शुन्धयध्वं शुन्धयै शुन्धयावहै शुन्धयामहै। लङि परस्मैपदपक्षे अशुन्धयत् अशुन्धयताम् अशुन्धयन् अशुन्धयः अशुन्धयतम् अशुन्धयत अशुन्धयम् अशुन्धयाव अशुन्धयाम। आत्मनेपदपक्षे अशुन्धयत अशुन्धयेताम् अशुन्धयन्त अशुन्धयथाः अशुन्धयेथाम् अशुन्धयध्वम् अशुन्धये अशुन्धयावहि अशुन्धयामहि। विधिनी परस्मैपदपक्षे शुन्धयेत् शुन्धयेतां शुन्धयेयुः शुन्धयेः शुन्धयेतं शुन्धयेत शुन्धयेयं शुन्धयेव शुन्धयेम। ततः आत्मनेपदपक्षे शुन्धयेत शुन्धयेयातां शुन्धयेरन् शुन्धयेथाः शुन्धयेयाथां शुन्धयेध्वं शुन्धयेय शुन्धयेवहि शुन्धयेमहि। ततः आशीर्लिङ्गि परस्मैपदपक्षे शुन्ध्यात् शुन्ध्यास्तां शुन्ध्यासुः शुन्ध्याः शुन्ध्यास्तं शुन्ध्यास्ता शुन्ध्यासं शुन्ध्यास्व शुन्ध्यास्म। आत्मनेपदपक्षे शुन्धयीषीष्ट शुन्धयीषीयास्तां शुन्धयीषीरन् शुन्धयीषीष्ठाः शुन्धयीषीयास्थां शुन्धयीषीढ्वं शुन्धयीषीय शुन्धयीषीवहि शुन्धयीषीमहि। ततः लुङि परस्मैपदपक्षे अशुशुन्धत् अशुशुन्धताम् अशुशुन्धन् अशुशुन्धः अशुशुन्धतम् अशुशुन्धत अशुशुन्धम् अशुशुन्धाव अशुशुन्धाम। आत्मनेपदपक्षे अशुशुन्धत अशुशुन्धेताम् अशुशुन्धन्त अशुशुन्धथाः अशुशुन्धेथाम् अशुशुन्धध्वम् अशुशुन्धे अशुशुन्धावहि अशुशुन्धामहि। ततः लुङि परस्मैपदपक्षे अशुन्धयिष्यत् अशुन्धयिष्यताम् अशुन्धयिष्यन् अशुन्धयिष्यः अशुन्धयिष्यतम् अशुन्धयिष्यत अशुन्धयिष्यम् अशुन्धयिष्याव अशुन्धयिष्याम। आत्मनेपदपक्षे अशुन्धयिष्यत अशुन्धयिष्येताम् अशुन्धयिष्यन्त अशुन्धयिष्यथाः अशुन्धयिष्येथाम् अशुन्धयिष्यध्वम् अशुन्धयिष्ये अशुन्धयिष्यावहि अशुन्धयिष्यामहि। ततः णिजभावपक्षे लटि शुन्धति शुन्धतः शुन्धन्ति शुन्धसि शुन्धत्थः शुन्धतः शुन्धामि शुन्धावः शुन्धामः। लिटि शुशुन्ध शुशुन्धत्तुः शुशुन्धुः शुशुन्धित शुशुन्धत्थुः शुशुन्ध शुशुन्ध शुशुन्धिव शुशुन्धिम। लुटि शुन्धिता शुन्धितारौ शुन्धितारः शुन्धितासि शुन्धितास्थः शुन्धितास्था शुन्धितास्मि शुन्धितास्वः शुन्धितास्मः। लृटि शुन्धिष्यति शुन्धिष्यतः शुन्धिष्यन्ति शुन्धिष्यसि शुन्धिष्यथः शुन्धिष्यथ शुन्धिष्यामि शुन्धिष्यावः शुन्धिष्यामः। लोटि शुन्धतु शुन्धतात् शुन्धतां शुन्धन्तु शुन्धशुन्धतात् शुन्धतं शुन्धत शुन्धानि शुन्धाव शुन्धाम। लङि अशुन्धत् अशुन्धताम् अशुन्धन् अशुन्धः अशुन्धतम् अशुन्धत अशुन्धम् अशुन्धाव अशुन्धाम। विधिनी शुन्धेत् शुन्धेतां शुन्धेयुः शुन्धेः शुन्धेतं शुन्धेत शुन्धेयं शुन्धेव शुन्धेम। आशीर्लिङ्गि शुद्ध्यात् शुद्ध्यास्तां शुद्ध्यासुः शुद्ध्याः शुद्ध्यास्तं शुद्ध्यास्त शुद्ध्यासं शुद्ध्यास्व शुद्ध्यास्म। यतो हि अयं धातुः अनिदित् अस्ति अतः न लोपः। अस्तु अग्रे लुङि लुङः रूपद्वयं मूल्यदत्तम् अस्ति अशुन्धित अशुन्धिष्टाम्। अस्तु अशुन्धीत अशुन्धिष्टाम् अशुन्धिषुः अशुन्धीः अशुन्धिष्टम् अशुन्धिष्टा अशुन्धिषम् अशुन्धिष्व अशुन्धिष्म इति इमानि रूपाणि अत्र भवन्ति। अग्रे धातुः वर्तते छाद अपवारणे स्वरितेत् नाम णिजभावपक्षे अपि उभयपदित्वम् अस्य धातोः भवति इति भावः। एवं खलु णिचि उपधावृद्धौ च छादि इति धातुः भवति। लटि परस्मै पदपक्षे छादयति छादयतः छादयन्ति छादयसि छादयथः छादयथ छादयामि छादयावः छादयामः।
आत्मनेपदपक्षे छादयते छादयेते छादयन्ते छादयसे छादयेथे छादयध्वे छादये छादयावहे छादयामहे। ततः लिटि परस्मैपदपक्षे छादयाञ्चकार छादयाञ्चकृतुः छादयाञ्चक्रुः छादयाञ्चकर्थ छादयाञ्चकृतुः छादयाञ्चक्र छादयाञ्चकार छादयाञ्चकर छादयाञ्चकृप छादयाञ्चकृम। भुवि लिटि छादयां बभूव छादयां बभूवतुः छादयां बभूवुः छादयां बभूविथ छादयां बभूवथुः छादयां बभूव छादयां बभूव छादयां बभूविव छादयां बभूविम। असि लिटि छादयामास छादयामासतुः छादयामासुः छादयामासिथ छादयामासथुः छादयामास छादयामास छादयामासिव छादयामासिम। आत्मनेपदपक्षे छादयाञ्चक्रे छादयाञ्चक्राते छादयाञ्चक्रिरे छादयाञ्चकृषे छादयाञ्चक्राथे छादयाञ्चकृड्वे छादयाञ्चक्रे छादयाञ्चकृवहे छादयाञ्चकृमहे। लुटि परस्मैपदपक्षे छादयिता छादयितारौ छादयितारः छादयितासि छादयितास्तः छादयितास्था छादयितास्मि छादयितास्वः छादयितास्मः। आत्मनेपदपक्षे छादयिता छादयितारौ छादयितारः छादयितासे छादयितासाथे छादयिताध्वे छादयिताहे छादयितास्वहे छादयितास्महे। लृटि परस्मैपदपक्षे छादयिष्यति छादयिष्यतः छादयिष्यन्ति छादयिष्यसि छादयिष्यतः छादयिष्यथ छादयिष्यामि छादयिष्यावः छादयिष्यामः। आत्मनेपदपक्षे छादयिष्यते छादयिष्येते छादयिष्यन्ते छादयिष्यसे छादयिष्येथे छादयिष्यध्वे छादयिष्ये छादयिष्यावहे छादयिष्यामहे। लोटि परस्मैपदपक्षे छादयतु छादयतात् छादयतां छादयन्तु छादय छादयतात् छादयतं छादयत छादयानि छादयाव छादयाम। आत्मनेपदपक्षे छादयतां छादयेतां छादयन्तां छादयस्व छादयेथां छादयध्वं छादयै छादयावहै छादयामहै। लङि परस्मैपदपक्षे अच्छादयत् अच्छादयताम् अच्छादयन् अच्छादयः अच्छादयतम् अच्छादयत अच्छादयम् अच्छादयाव अच्छादयाम। आत्मनेपदपक्षे अच्छादयत अच्छादयेताम् अच्छादयन्त अच्छादयथाः अच्छादयेथाम् अच्छादयध्वम् अच्छादये अच्छादयावहि अच्छादयामहि। ततः विधिनी परस्मैपदपक्षे छादयेत् छादयेतां छादयेयुः छादयेः छादयेतं छादयेत छादयेयं छादयेव छादयेम। आत्मनेपदपक्षे छादयेत छादयेयातां छादयेरन् छादयेथाः छादयेयाथां छादयेध्वं छादयेय छादयेवहि छादयेमहि। ततः आशीलिङ्गि परस्मैपदपक्षे छाद्यात् छाद्यास्तां छाद्यासुः छाद्याः छाद्यास्तं छाद्यास्त छाद्यासं छाद्यास्व छाद्यास्म। आत्मनेपदपक्षे छादयीषीष्ट छादयीषीयास्तां छादयीषीरन् छादयीषीष्ठाः छादयीषीयास्तां छादयीषीध्वं छादयीषीय छादयीषीवहि छादयीषीमहि। ततः लुङि परस्मैपदपक्षे अचिच्छद् अचिच्छदत् अचिच्छदताम् अचिच्छदन् अचिच्छदः अचिच्छदतम् अचिच्छदत अचिच्छदम् अचिच्छदाव अचिच्छदाम। आत्मनेपदपक्षे अचिच्छदत अचिच्छदेताम् अचिच्छदन्त अचिच्छदथाः अचिच्छदेथाम् अचिच्छदध्वम् अचिच्छदे अचिच्छदावहि अचिच्छदामहि। ततः लृङि परस्मैपदपक्षे अच्छादयिष्यत् अच्छादयिष्यताम् अच्छादयिष्यन् अच्छादयिष्यः अच्छादयिष्यतम् अच्छादयिष्यत अच्छादयिष्यम् अच्छादयिष्याव अच्छादयिष्याम। आत्मनेपदपक्षे अच्छादयिष्यत अच्छादयिष्येताम् अच्छादयिष्यन्त अच्छादयिष्यथाः अच्छादयिष्येथाम् अच्छादयिष्यत् अच्छादयिष्यध्वम् अच्छादयिष्ये अच्छादयिष्यावहि अच्छादयिष्यामहि इति। णिच् पक्षे णिजभावपक्षे लटि परस्मैपदे छदति छदतः छदन्ति छदसि छदतः छदन् छदत्थ छदामि छदावः छदामः। आत्मनेपदपक्षे छदते छदेते छदन्ते छदेसे छदस्य छदेथे छदध्वे छदे छदावहे छदामहे। लिटि चच्छाद चच्छदतुः चच्छदुः चच्छदिथ चच्छदत्थुः चच्छद चच्छाद चच्छद चच्छदिव चच्छदिम। लुटि नैव लिटि आत्मनेपदपक्षे चच्छाते नैव चच्छे चच्छाते चच्छिरे
चच्छिषे चच्छाते चच्छिद्वे चच्छे चच्छिवहे चच्छिमहे एवं खलु। लुटि परस्मैपदपक्षे छदिता छदितारु छदितारः छदितासि छदितास्थः छदितास्थ छदितास्मि छदितास्वः छदितास्मः। आत्मनेपदपक्षे छदिता छदितारु छदितारः छदितासे छदितासाथे छदिताध्वे छदिताहे छदितास्वहे छदितास्महे। लृटि परस्मैपदपक्षे छदिष्यति छदिष्यतः छदिष्यन्ति छदिष्यसि छदिष्यत्थः छदिष्यथः छदिष्यामि छदिष्यावः छदिष्यामः। ततः लोटि परस्मैपदपक्षे छदतु छदतात् छदतां छदन्तु छद छदतात् छदतं छदत छदानि छदाव छदाम। लङि अच्छदत् अच्छदताम् अच्छदन् अच्छदः अच्छदतम् अच्छदत अच्छदम् अच्छदाव अच्छदाम। विधिलिङि छदेत् छदेतां छदेयुः छदेह छदेतं छदेत छदेयं छदेव छदेम। आशीलिङि छद्यात् छद्यास्तां छद्यासुः छद्याः छद्यास्तं छद्यास्त छद्यासं छद्यास्व छद्यास्म। तत्र मया लोटि आत्मनेपदपक्षे नोक्तानि खलु, वदामि। छदतां छदेतां छदन्तां छदस्व छदेतां छदध्वं छदै छदावहि छदामहि। एवं लङि आत्मनेपदे अपि वदामि। अच्छदत अच्छदेताम् अच्छदन्त अच्छदथाः अच्छदेताम् अच्छदध्वम् अच्छदे अच्छदावहि अच्छदामहि। एवं विधिलिङि आत्मनेपदपक्षे छदेता छदेयातां छदेरन् छदेथाः छदेयाथां छदेध्वं छदेय छदेवहि छदेमहि। इदानीम् आश्लिङि परस्मैपदपक्षे छद्यात् छद्यास्तां छद्यासुः छद्याः छद्यास्तं छद्यास्त छद्यासं छद्यास्व छद्यास्म। आत्मनेपदपक्षे छदिशीष्ट छदिशीयास्तां छदिशीरन् छदिशीष्ठाः छदिशीयास्तां छदिशीढ्वं छदिशीय छदिशीवहि छदिशीमहि। तत्र लुङि अतोहलादेर्लघोः इति पुरस्कृत्य आत्मनेपदपक्षे अच्छादीत् अच्छदीत् अच्छादिष्टाम् अच्छदिष्टाम् अच्छादिषुः अच्छदिषु अच्छादीः अच्छदीः अच्छादिष्टम् अच्छदिष्टम् अच्छादिष्ट अच्छदिष्ट अच्छादिशम् अच्छदिष्यम् अच्छादिष्व अच्छदिष्व अच्छादिष्म अच्छदिष्म। आत्मनेपदपक्षे अच्छिष्ट अच्छिषास्ता अच्छदिष्ट अच्छदिष्ट अच्छदिशाताम् अच्छदिशत अच्छदिष्ठाः अच्छदिशाताम् अच्छदिढ्वम् अच्छदिशि अच्छदिष्वहि अच्छदिष्महि। आत्मनेपद लृङि परस्मैपदपक्षे अच्छदिष्यत् अच्छदिष्यताम् अच्छदिष्यन् अच्छदिष्यः अच्छदिष्यतम् अच्छदिष्यत अच्छदिष्यम् अच्छदिष्याव अच्छदिष्यामः। आत्मनेपदपक्षे अच्छदिष्यत अच्छदिष्येताम् अच्छदिष्यन्त अच्छदिष्यथाः अच्छदिष्येथाम् अच्छदिष्यध्वम् अच्छदिष्ये अच्छदिष्यावहि अच्छदिष्यामहि इति इमानि रूपाणि अस्य धातोः भवन्ति। अग्रे धातुः वर्तते जुष परितर्कणे। परितर्कणम् ऊहः हिंसा वा परितर्पणे इत्यन्ये परितर्पणं परितृप्तिक्रिया अर्थविवेचनं कृतं। ततः ण्यन्तः जोषयति इति प्रयोगः निजभावपक्षः पक्षे जोषति इति च प्रयोगः प्रदत्तः वर्तते मूले। अग्रे कथयति प्रीतिसेवनयोर्जुषते इति तुदादौ सः तु पूर्वं प्रवृत्तः। अस्तु, रूपाणि वदामः। णिचि लघुपदगुणे च सति जोषि इति धातुः भवति। तस्य लटि परस्मैपदपक्षे जोषयति जोषयतः जोषयन्ति जोषयसि जोषयथः जोषयथ जोषयामि जोषयावः जोषयामः। आत्मनेपदपक्षे जोषयते जोषयेते जोषयन्ते जोषयसे जोषयेथे जोषयद्भे जोषये जोषयावहे जोषयामहे। ततः लिटि परस्मैपदपक्षे जोषयाञ्चकार जोषयाञ्चक्रुतुः जोषयाञ्चक्रुः जोषयाञ्चकर्थ जोषयाञ्चक्रुतुः जोषयाञ्चक्र जोषयाञ्चकार जोषयाञ्चकर जोषयाञ्चक्रुव जोषयाञ्चक्रुम। भुविलिटि जोषयां बभूव जोषयां बभूवतुः जोषयां बभूवुः जोषयां बभूविथ जोषयां बभूवथुः जोषयां बभूव जोषयां बभूव जोषयां बभूविव जोषयां बभूविम। ततः असिलिटि जोषयामास जोषयामासतुः जोषयामासुः जोषयामासिथ जोषयामासथुः जोषयामास जोषयामास जोषयामासिव जोषयामासिम। ततः आत्मनेपदपक्षे जोषयाञ्चक्रे जोषयाञ्चक्राते जोषयाञ्चक्रिरे जोषयाञ्चकृषे जोषयाञ्चक्राथे जोषयाञ्चकृड्भे जोषयाञ्चक्रे जोषयाञ्चकृवहे जोषयाञ्चकृमहे। ततः लुटि परस्मैपदपक्षे
जोषयिता जोषयितारौ जोषयितारः जोषयितासि जोषयितास्थः जोषयितास्था जोषयितास्मि जोषयितास्वः जोषयितास्मः आत्मनेपदपक्षे जोषयिता जोषयितारौ जोषयितारः जोषयितासे जोषयितासाथे जोषयिताध्वे जोषयिताहे जोषयितास्वहे जोषयितास्महे। ततः लृटि परस्मैपदपक्षे जोषयिष्यति जोषयिष्यतः जोषयिष्यन्ति जोषयिष्यसि जोषयिष्यथः जोषयिष्यथ जोषयिष्यामि जोषयिष्यावः जोषयिष्यामः आत्मनेपदपक्षे जोषयिष्यते जोषयिष्येते जोषयिष्यन्ते जोषयिष्यसे जोषयिष्येथे जोषयिष्यद्भे जोषयिष्ये जोषयिष्यावहे जोषयिष्यामहे। ततः लोटि परस्मैपदपक्षे जोषयतु जोषयतात् जोषयतां जोषयन्तु जोषय जोषयतात् जोषयतं जोषयता जोषयाणि जोषयाव जोषयाम आत्मनेपदपक्षे जोषयतां जोषयेतां जोषयन्तां जोषयस्व जोषयेथां जोषयध्वं जोषयै जोषयावहै जोषयामहै। लङि परस्मैपदपक्षे अजोषयत् अजोषयताम् अजोषयन् अजोषयः अजोषयतम् अजोषयत अजोषयम् अजोषयाव अजोषयाम आत्मनेपदपक्षे अजोषयता अजोषयेताम् अजोषयन्ता अजोषयथाः अजोषयेथाम् अजोषयध्वम् अजोषये अजोषयावहि अजोषयामहि। ततः विधिनी परस्मैपदपक्षे जोषयेत् जोषयेतां जोषयेयुः जोषयेः जोषयेतं जोषयेत जोषयेयं जोषयेव जोषयेम आत्मनेपदपक्षे जोषयेत जोषयेयातां जोषयेरन् जोषयेथाः जोषयेयाथां जोषयेध्वं जोषयेय जोषयेवहि जोषयेमहि। ततः आशीलिङ्गि परस्मैपदपक्षे जोष्यात् जोष्यास्तां जोष्यासुः जोष्याः जोष्यास्तं जोष्यास्त जोष्यासं जोष्यास्व जोष्यास्म आत्मनेपदपक्षे जोषयिषीष्ट जोषयिषीयास्तां जोषयिषीरन् जोषयिषीष्ठाः जोषयिषीयास्थां जोषयिषीढ्वं जोषयिषीय जोषयिषीवहि जोषयिषीमहि। ततः लुङि परस्मैपदपक्षे अजूजुषत् अजूजुषताम् अजूजुषन् अजूजुषः अजूजुषतम् अजूजुषत अजूजुषम् अजूजुषाव अजूजुषाम आत्मनेपदपक्षे अजूजुषत अजूजुषेताम् अजूजुषन्त अजूजुषथाः अजूजुषेथाम् अजूजुषध्वम् अजूजुषे अजूजुषावहि अजूजुषामहि। ततः लृङि परस्मैपदपक्षे अजोषयिष्यत् अजोषयिष्यताम् अजोषयिष्यन् अजोषयिष्यः अजोषयिष्यतम् अजोषयिष्यत अजोषयिष्यम् अजोषयिष्याव अजोषयिष्याम आत्मनेपदपक्षे अजोषयिष्यत अजोषयिष्येताम् अजोषयिष्यन्त अजोषयिष्यथाः अजोषयिष्येथाम् अजोषयिष्यध्वम् अजोषयिष्ये अजोषयिष्यावहि अजोषयिष्यामहि। निजभावपक्षे लटि जोषति जोषतः जोषन्ति जोषसि जोषथः जोषथ जोषामि जोषावः जोषामः। डिटि जुजोष जुजुषतुः जुजुषुः जुजोषिथ जुजुषथुः जुजुष जुजोष जुजुषिव जुजुषिम। लुटि जोषिता जोषितारौ जोषितारः जोषितासि जोषितास्थः जोषितास्थ जोषितास्मि जोषितास्वः जोषितास्मः। लृटि जोषिष्यति जोषिष्यतः जोषिष्यन्ति जोषिष्यसि जोषिष्यत्थः जोषिष्यथ जोषिष्यामि जोषिष्यावः जोषिष्यामः। लोटि जोषतु जोषतात् जोषतां जोषन्तु जोष जोषतात् जोषतं जोषत जोषाणि जोषाव जोषाम। लङि अजुषत् अजुषताम् अजुषन् अजुषः अजुषतम् अजुषत अजुषम् अजुषाव अजुषाम। विधिनी जोषेत् जोषेतां जोषेयुः जोषेः जोषेतं जोषेत जोषेयं जोषेव जोषेम। आशीलिङ्गि जुष्यात् जुष्यास्तां जुष्यासुः जुष्याः जुष्यास्तं जुष्यास्त जुष्यासं जुष्यास्व जुष्यास्म। लुङि अजोषीत् अजोषिष्टाम् अजोषिषुः अजोषीः अजोषिष्टम् अजोषिष्ट अजोषिषम् अजोषिष्व अजोषिष्म। लृङि अजोषिष्यत् अजोषिष्यताम् अजोषिष्यन् अजोषिष्यः अजोषिष्यतम् अजोषिष्यत अजोषिष्यम् अजोषिष्याव अजोषिष्याम इति इमानि अत्र रूपाणि भवन्ति। अग्रे धातुः दृश्यते मूले धूञ् कम्पने। कम्पनार्थकः एषः धातुः। तत्र अग्रे कथयति मूले किमपि उच्यते व्याख्यात्र किमपि उच्यते वा नैव अग्रे वक्ष्यति। अस्तु मूले कथयति णावित्यधिकृत्य धूञ् प्रीङोर्नुग् वक्तव्यः इति वार्तिकम् अस्ति। नाम णिचि तत्र धूञ् इति धातोः
अपि च प्रियतर्पणे इति धातोः च णिचि परतः नाम नुक् वक्तव्यः, नाम नुगागमः वक्तव्यः। तथा चेत् धूनि इति धातुः सिद्धः भवति। एवं खलु? अस्तु, तर्हि अत्रापि एतेन वार्तिकेन नुग् भवति। अतः वयम् आदौ एतं नुकं पुरस्कृत्य णिचि परतः रूपाणि कथयामः। अयं ञित् भवति, अतः णिजभावपक्षे अपि उभयपदित्वम् अस्य धातोः भवति। स्वरितञ्ञितः कर्तृभिप्राये क्रियाफले इति शास्त्रद्वारा। आम्, तत्र णिचि नुकि धूनि इति धातुः अत्र सिद्धः भवति। अस्य लटि परस्मैपदपक्षे धूनयति धूनयतः धूनयन्ति, धूनयसि धूनयत्थः धूनयथ, धूनयामि धूनयावः धूनयामः। एवं खलु? कम्पनार्थकः अयं धातुः इत्यपि स्मर्तव्यम्। अस्तु, आत्मनेपदपक्षे लटि धूनयते धूनयते धूनयन्ते धूनयसे धूनयेथे धूनयध्वे धूनये धूनयावहे धूनयामहे। लिटि परस्मैपदपक्षे धूनयाञ्चकार धूनयाञ्चक्रतुः धूनयाञ्चक्रुः, धूनयाञ्चकर्थ धूनयाञ्चकृतुः धूनयाञ्चक्र धूनयाञ्चकार धूनयाञ्चक्र धूनयाञ्चकृभ धूनयाञ्चकृम। भुवि लिटि धूनयां बभूव धूनयां बभूवतुः धूनयां बभूवुः धूनयां बभूविथ धूनयां बभूवथुः धूनयां बभूव, धूनयां बभूव धूनयां बभूविव धूनयां बभूविम। असि लिटि धूनयामास धूनयामासतुः धूनयामासुः धूनयामासिथ धूनयामासतुः धूनयामास धूनयामास धूनयामासिव धूनयामासिम। ततः आत्मनेपदपक्षे धूनयाञ्चक्रे धूनयाञ्चक्राते धूनयाञ्चक्रिरे धूनयाञ्चकृषे धूनयाञ्चक्राथे धूनयाञ्चकृभ्ये, धूनयाञ्चक्रे धूनयाञ्चकृभे धूनयाञ्चकृमहे। लुटि परस्मैपदपक्षे धूनयिता धूनयितारौ धूनयितारः धूनयितासे धूनयितासाथे धूनयिताध्वे धूनयिताहे धूनयितास्वहे धूनयितास्महे। आत्मनेपदपक्षे धूनयिता धूनयितारौ धूनयितारः धूनयितासे धूनयितासाथे धूनयिताध्वे धूनयिताहे धूनयितास्वहे धूनयितास्महे। लृटि परस्मैपदपक्षे धूनयिष्यति धूनयिष्यतः धूनयिष्यन्ति धूनयिष्यसि धूनयिष्यथः धूनयिष्यथ धूनयिष्यामि धूनयिष्यावः धूनयिष्यामः। आत्मनेपदपक्षे धूनयिष्यते धूनयिष्येते धूनयिष्यन्ते धूनयिष्यसे धूनयिष्येथे धूनयिष्यध्वे धूनयिष्ये धूनयिष्यावहे धूनयिष्यामहे। ततः लोटि परस्मैपदपक्षे धूनयतु धूनयतात् धूनयतां धूनयन्तु धूनय धूनयतात् धूनयतं धूनयत धूनयानि धूनयाव धूनयाम। आत्मनेपदपक्षे धूनयतां धूनयेतां धूनयन्तां धूनयस्व धूनयेथां धूनयध्वं धूनयै धूनयावहै धूनयामहै। ततः लङि परस्मैपदपक्षे अधूनयत् अधूनयताम् अधूनयन् अधूनयः अधूनयतम् अधूनयत अधूनयम् अधूनयाव अधूनयाम। आत्मनेपदपक्षे अधूनयत अधूनयेताम् अधूनयन्त अधूनयथाः अधूनयेथाम् अधूनयध्वम् अधूनये अधूनयावहि अधूनयामहि। ततः विधिनि परस्मैपदपक्षे धूनयेत् धूनयेतां धूनयेयुः धूनयेः धूनयेतं धूनयेत धूनयेयं धूनयेव धूनयेम। आत्मनेपदपक्षे धूनयेत धूनयेयातां धूनयेरन् धूनयेथाः धूनयेयाथां धूनयेध्वं धूनयेय धूनयेवहि धूनयेमहि। आशीलिङ्गि परस्मैपदपक्षे धून्यात् धून्यास्तां धून्यासुः धून्याः धून्यास्तं धून्यास्त धून्यासं धून्यास्व धून्यास्म। आत्मनेपदपक्षे धूनयिषीष्ट धूनयिषीयास्तां धूनयिषीरन् धूनयिषीष्ठाः धूनयिषीयास्तां धूनयिषीढ्वं धूनयिषीय धूनयिषीवहि धूनयिषीमहि। ततः लुङि परस्मैपदपक्षे अदूधुनत् अदूधुनताम् अदूधुनन् अदूधुनः अदूधुनतम् अदूधुनत अदूधुनाव अदूधुनम् अदूधुनाव अदूधुनाम। आत्मनेपदपक्षे अदूधुनत अदूधुनेताम् अदूधुनन्त अदूधुनथाः अदूधुनेथाम् अदूधुनध्वम् अदूधुने अदूधुनावहि अदूधुनामहि। ततः लृङि परस्मैपदपक्षे अधूनयिष्यत् अधूनयिष्यताम् अधूनयिष्यन् अधूनयिष्यः अधूनयिष्यतम् अधूनयिष्यत अधूनयिष्यम् अधूनयिष्याव अधूनयिष्याम। आत्मनेपदपक्षे
अधून इष्यत अधून इष्येताम् अधून इष्यन्त अधून इष्यथाः अधून इष्येथाम् अधून इष्यध्वम् अधून इष्ये अधून इष्यावहि अधून इष्यामहि। णिजभावपक्षे लटिपरस्मैपदपक्षे धवति धवतः धवन्ति एवं खलु। धू तिप् शप् धातोः गुणः अपादेशश्च। धवसि धवतः धवथ धवामि धवावः धवामः आत्मनेपदपक्षे धवते धवेते धवन्ते धवसे धवेथे धवद्भे धवे धवावहे धवामहे। लीटिपरस्मैपदपक्षे दुधाव दुधुवतुः दुधुवुः दुधुविध दुधुवथुः दुधुव दुधाव दुधुविव दुधुविम आत्मनेपदपक्षे दुधुवे दुधुवाते दुधुविरे दुधुविषे दुधुवाथे दुधुविद्भे दुधुवे दुधुविवहे दुधुविमहे। लुटिपरस्मैपदपक्षे धविता धवितारौ धवितारः धवितासि धवितास्थः धवितास्थ धवितास्मि धवितास्वः धवितास्मः आत्मनेपदपक्षे धविता धवितारौ धवितारः धवितासे धवितासाथे धविताद्भे धविताहे धवितास्वहे धवितास्महे। ततः लृटिपरस्मैपदपक्षे धविष्यति धविष्यतः धविष्यन्ति धविष्यसि धविष्यथः धविष्यथ धविष्यामि धविष्यावः धविष्यामः आत्मनेपदपक्षे धविष्यते धविष्येते धविष्यन्ते धविष्यसे धविष्येथे धविष्यध्वे धविष्ये धविष्यावहे धविष्यामहे। लुटिपरस्मैपदपक्षे धवतु धवताद् धवतां धवन्तु धवधवताद् धवतं धवत धवानि धवाव धवाम आत्मनेपदपक्षे धवतां धवेतां धवन्तां धवस्व धवेथां धवध्वं धवै धवावहै धवामहै। लङिपरस्मैपदपक्षे अधवत् अधवताम् अधवन् अधवः अधवतम् अधवत अधवम् अधवाव अधवाम आत्मनेपदपक्षे अधवता अधवता अधवेताम् अधवन्ता अधवथाः अधवेथाम् अधवध्वम् अधवे अधवावहि अधवामहि। विधिनीयपरस्मैपदपक्षे धवेद् धवेतां धवेयुः धवेः धवेतं धवेत धवेयं धवेव धवेम आत्मनेपदपक्षे धवेता धवेयातां धवेरन् धवेथाः धवेयाथां धवेध्वं धवेय धवेवहि धवेमहि। आशीर्लिङ्गिपरस्मैपदपक्षे धूयाद् धूयास्तां धूयासुः धूयाः धूयास्तं धूयास्त धूयासं धूयास्व धूयास्म आत्मनेपदपक्षे धविशीष्ट धविषीयास्तां धविषीरन् धविशीष्ठाः धविषीयास्थां धविषीढ्वं धविषीय धविषीवहि धविषीमहि। ततः लुङिपरस्मैपदपक्षे अधावीत् अधाविष्टाम् अधाविषुः अधावीः अधाविष्टम् अधाविष्टः अधाविषम् अधाविश्व अधाविष्म आत्मनेपदपक्षे अधविष्ट अधविष्ट अधविषाताम् अधविषत अधविष्ठाः अधविषाथाम् अधविड्ढम् अधविषि अधविश्वहि अधविष्महि। ततः लृङः परस्मैपदपक्षे अधविष्यत् अधविष्यताम् अधविष्यन् अधविष्यः अधविष्यतम् अधविष्यत अधविष्यम् अधविष्याव अधविष्याम आत्मनेपदपक्षे अधविष्यत अधविष्येताम् अधविष्यन्तः अधविष्यथाः अधविष्येथाम् अधविष्यध्वम् अधविष्ये अधविष्यावहि अधविष्यामहि इति एवं रूपाणि भवन्ति। अग्रे केचन सैद्धान्तिकाः विषयाः मतभेदं च पुरस्कृत्य अत्र उच्यमानाः विषयाः वर्तन्ते। कथयति अग्रे ग्रन्थकारः केचित्तु धूयप्रीणोर्नुग्वक्तव्यः इति वार्तिकं खलु पठितम् अधुना इति पठित्वा प्रीणाति साहचर्यात् धुनातेरेव नुकमाहुः इति। एवं नाम क्र्यादिस्थः यः धूय इति धातुः वर्तते यस्य धुनाति धुनीतः धुनन्ति इत्यादीनि रूपाणि भवन्ति एवं खलु तस्य एव नुगागमः भवति। अत्र प्रकृते पठितस्य तु नुगागमः न भवति इति आहुः इति केचन जनाः कथयन्ति। तर्हि तेषां मते नुगागमः न भवति। धू णिच् अजन्तस्य अङ्गस्य अचुण्यणितित्यनेन वृद्धिः धौ इ आवादेश धावयि धावि इति णन्तः धातुः तेषां मते भवति। तेषां मते धावयति इत्यादीनि रूपाणि भवन्ति। तानि रूपाणि वयम् अग्रिमपाठे पठिष्यामः। अद्यतनपाठः अत्रैव उपसंह्रियते। मङ्गलं कुर्मः।
रौद्रार्हन्ति जणैर्गुण्यैर्महर्षिभिरहृदिवन्तोष्टुयमानोऽप्यगुणो विभुर्विजयतेतरां पूर्वार्धे कथितास्तुर्यपञ्चमाध्यायवृत्तिनः प्रत्यया अथ कथ्यन्ते तृतीयाध्यायगोचराः। एवञ्च चुरादिप्रकरणस्यास्य अस्माकं क्रमे एषः 38 पाठः सम्पन्नतां गतः। नमः सर्वेभ्यः श्रोतृभ्यः भवेभ्यः।